हरिः ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। वयम् अतिमानस उषोदयः इव अतिमानस शक्तेः प्रभावस्य विषये किञ्चित् ज्ञातवन्तः। तत् 1956 फेब्रवरी 29 नवविंशति दिनाङ्के फेब्रवरी मासे तत्र 1955तमे वर्षे तत्र आगतम्। अतः तस्य अवतरणस्य विषये वयं किञ्चिदिव पूर्वं दृष्टवन्तः। इदानीं तद्विषये एव तत्र श्रीमातुः पात्रम् अग्रे तया किं कृतम् इत्यादिकम् अस्माभिः चिन्तनीयमस्ति। वयं चिन्तयामः इदानीं। यतः 56 अनन्तरम् अस्माभिः अन्यदेकं ज्ञातव्यं। 50तमे वर्षे भौतिकनिष्क्रमणम् अभवत् केवलम् अतिमानस अवतरणाय एव इति। तर्हि 6 वर्षाणि श्रीमातुः कार्यम् अन्यदपि वयं चिन्तितवन्तः पूर्वं। तत्र श्री अरविन्दस्य शक्तिः तस्मात् श्रीमातरि प्रविष्टा। यदा तस्य श्री अरविन्दस्य भौतिकनिष्क्रमणम् अभवत् तदा तत्र तेन सम्पादितां शक्तिं सर्वमपि एतस्यै दत्त्वा अत्र पृथिव्या भवत्या किं करणीयं, श्रीमाता इव अम्बायाः स्थाने स्थित्वा भवत्या किं करणीयम् इत्यादिकं सर्वमपि श्रीमात्रं तत्र श्री अरविन्दः उक्तवान् इति वयं पूर्वं किञ्चित् ज्ञातवन्तः। अग्रे तस्मिन् दिने सायं समये क्रीडास्थले सामूहिक ध्यान संचालन समये किञ्चन तेजः दृढम् अस्मासु स्थितम् आसीत् इति। तत्र तदा ये आसन् तेषु कस्यचित् अनुभवः अस्ति। साक्षात् श्रीमाता अपि एतत् सन्दर्भं स्वीकृत्य वदन्ती आसीत्, कथं पृथिवीं प्रति सा शक्ति आगता, तत्र एषा माता अम्बा आनीता इति वयम् इदानीम् अत्र तस्याः वचनेषु एव पश्यामः। तदा अहम् एतस्य विश्वस्य अपेक्षया विशालतया स्वर्णमयदेहेन आसम्। पृथक् सा तत्र प्रपञ्चात् पृथक् सा एवं तत्र स्वर्णमयदेहेन सा तत्र अस्ति इति। मम पुरतः दैवात् प्रपञ्चं भिन्नं कुर्वत् इत्युक्ते प्रपञ्चात् भिन्नं सुवर्णद्वारं पिहितम् आसीत्। एकं द्वारं पिहितमस्ति। द्वारस्य एकस्मिन् पार्श्वे विश्वं सर्वम् अस्ति। तर्हि द्वारस्य अनन्तरं पश्चात् किमस्ति न जानीमः। किन्तु माता वदति, अहं यदा तत् द्वारं पश्यन्ती आसम् तदा मम मनसि काचित् वाणी आगता। किमिति? सम्प्रति समयः आसन्नः इति। उद्देशः कः? प्रायः द्वार उद्घाटनस्य समयः आसन्नः इति श्रीमाता ज्ञातवती। अतः सा एकं दृढं संकल्पं स्वीकृत्य तत्र एकं सुवर्णदण्डं स्वीकृत्य
ఏకేనైవ ప్రహారేణ పిహితం తత్ ద్వారం భంజితవతి. తత్ర ద్వారం భగ్నమభవత్, ద్వారస్య ఉద్ఘాటనమభవత్. తదా కిమ్ అభవత్? తావతా ఏవ తత్ ద్వారం భగ్నం భూత్వా తత్ర హిరణ్మయ తేజః, తేజసా అతిమానస శక్తి అవిచ్ఛిన్నతయా ప్రవాహ రూపేణ భూమౌ ప్రవహతి స్మ, స్రవతి స్మ इति माता उक्तवती. अत्र तत्र इत्युक्ते सा एव अतिमानसशक्तिः इति. अत्र किञ्चित् एकक्षणं मौनं वयम् एतां दृश्यं यदि नित्यं स्मरामः, का सा शक्तिः इति ज्ञातुं वयं शक्नुमः भवेम इति मम अनुभूतिः वदति. तर्हि तत्र यदा सा शक्ति इत्युक्ते अतिमानसशक्तिः श्री अरविन्दस्य तपः प्रभावेन तत्र श्रीमातुः प्रयत्नेन तत्र षट् पञ्चतः गोल्डन् डे इति वदन्ति इति वयं पूर्वं चिन्तितवन्तः. तस्मिन् दिने एव अत्र आगतम्. यदि किम् इति चिन्तयामः तर्हि अद्य अस्मिन् वर्षे स्थित्वा वयं किम् अभवत् इति ततः परं 50 तत्र वर्ष अनन्तरम् इत्युक्ते प्रायः 56 अनन्तरं किम् अभवत् इति कृपया सर्वे परिशीलयन्तु. पृथिव्यां किम् अभवत् इति परिशीलयन्तु. परिवर्तनानि कुत्र कुत्र आगतानि इति परिशीलयन्तु. प्रगतिः कुत्र कुत्र आगतं, कीदृशी प्रगतिः, कीदृशं परिवर्तनम् इति विषये सर्वे चिन्तयन्तु. किन्तु यावत् अपेक्षितं तावत् आगतं वा, इतोपि तत्र निरीक्षते सा शक्तिः, तत् स्वीकर्तुं वयं न सिद्धाः स्मः. यावत् अस्माकं शक्तिः भवति तावत् वयं प्राप्नुवन्तः स्मः, तद् इतोपि वर्धनीयम्. अतः तस्याः विषये इतोपि किञ्चित् अग्रे अद्य चिन्तयामः. सा तत्र विस्तरे विद्यमानं ज्ञानं, शक्तिः, सामरस्यं, परिपूर्णता इति तत्र सा तस्याः एका एव मूर्तिः सा, किन्तु चतुर्धा सा स्वयं तां सा विभक्तवती. सा एका अस्ति, चतस्रः तत्र भागाः अपि. शक्तयः इति चिन्तयामः. महेश्वरी, महाकाली, महालक्ष्मी, महासरस्वती इति. तत्र केवलम् एताः शक्तयः इति ज्ञात्वा वयं किं कुर्मः? व्यक्तिस्तरे एताः महामातरः प्रत्येकशः तिसृषु शक्तिरूपेषु स्वयं आत्मानं विभज्य सा अभिव्यक्तीकरोति. चतुर्थमपि अत्र ज्ञायते. सत् चित् आनन्दः इति महेश्वरी इति, जीवः तेजः शक्तिः महाकाली इति, सौभाग्यं समता सौन्दर्यं च महालक्ष्मीः, युवता ज्ञानं परिपूर्णता महासरस्वती. एतत् सर्वमपि आवश्यकम्. एकस्मिन् अत्र किमपि प्राचीनविषयः साम्प्रदायविषयेषु इत्युक्ते पूर्वं ये यथा चिन्तितवन्तः किमपि एकमस्ति चेत् पर्याप्तम् इत्यादिकं किमपि नास्ति. सर्वमपि आवश्यकं. किन्तु अत्र विभागस्य ज्ञानं किमर्थम् इत्युक्ते एते गुणाः अस्याः शक्तेः अध्वर्यवे सन्ति इति अस्माभिः ज्ञातव्यं, ज्ञातुं शक्यते इति. एवं व्यक्तिगता, विश्वगता, विश्वातीता स्तराः
सर्वाः अपि शक्तिः गृहीत्वा तत्र तस्याः पराशक्तिः अस्ति प्रेमतत्त्वं बोधयति अस्माकं। सर्वमपि अत्यन्तप्रेम्णा सम्पादनीयमस्ति। तस्याः प्रेम्णा, प्रेमा इत्युक्ते किमपि अन्यथा न, भक्तिः एव प्रेम। तर्हि एताः विभूतिः सर्वाः ज्ञात्वा सचेतनं जगत् एकस्मिन्नेव समये स्वयम् आत्मनि एव अनुसन्धानितं कृत्वा अभिव्यक्तीकर्तुम् एव पूर्णयोगः श्री अरविन्देन आविष्कृतः। अतः पूर्णयोगे एतस्याः प्रकृतेः निष्क्रमणमात्रमेव न पर्याप्तम्। इत्युक्ते प्रकृतेः निष्क्रमणम् इत्युक्ते प्रपञ्चस्य निष्क्रमणम् इत्युक्ते मरणम् इति, शारीरकत्यागः इति, तत्र मोक्षः यद् भवति तत् न पर्याप्तम्। प्रकृतिः अपि रूपान्तरीकरणं भवेत्, प्रकृतेः रूपान्तरीकरणम् अपि भवेत् एव। तथा तदर्थमेव तस्याः महाशक्तिस्वरूपिण्याः अस्मिन् जगति अभिव्यक्तीकरणम् एव पूर्णयोगस्य परमार्थः, अन्तरार्थः, तत्र सार्थकतः च। एतत् अस्माभिः ज्ञातव्यम्। तत्र प्रकृतेः रूपान्तरीकरणं, प्रकृतेः रूपान्तरीकरणं, ट्रान्स्फर्मेशन् आफ् द वर्ल्ड्, एतत् अस्माभिः ज्ञातव्यमस्ति। तदा एव अस्माभिः सम्प्रति अनुभूयमानाः बाधाः, मृत्युः, समस्याः, अशान्तिः तत्र सर्वमपि विनष्टाः भवन्ति, दूरं गच्छन्ति। तां महाशक्तिं मानवानां समीपम् आनीय प्रतिष्ठापितुमेव अरविन्दः अवतीर्णः। तत्र क्षम्यतां, श्री अरविन्दः अवतीर्णः अत्र भूमिम् आगतवान्। अत्र भूमिम् आगत्य मानवः सन् अस्मासु सञ्चरन् सः महोदयः प्रयत्नं कृतवान्। अतः तत्र तत् प्राप्य सः दर्शितवान्, मार्गं स्थापितवान्, रोड् स्थापितवान्। अस्माभिः गन्तव्यं तं मार्गं ज्ञात्वा। तत्र सः श्री अरविन्दः स्थापितवान्। श्रीमाता गमनस्य वाहनानि अपि अस्माकं कृते निर्माणं कृतवती। तद् वाहनस्य आरोहणाय यदि लौकिकरूपेण यदि चिन्तयामः, कुत्रापि गन्तुं यदि बस् टिकेट्, रैल् टिकेट्, फ्लैट् टिकेट् इव तत्र केचन नियमाः भवन्ति। तान् नियमान् स्वीकृत्य तत्र पालयन्तः वयं तां चीटिकां यदि स्वीकुर्मः तर्हि तद् वाहनम् आरुह्य गन्तुं शक्नुमः। वयं सर्वे अस्मान् परितः सञ्चरन्तीम् एतां शक्तिं प्रति उन्मुखाः भूत्वा अस्माकं जीवनं परिपूर्णतादिशं यदि नयामः, नेतुमेव वयं स्मः इति अस्माभिः ज्ञातव्यम्। कृपया एतत् श्रुत्वा मौनेन तिष्ठन्तु। वयं किञ्चित् एतद्विषये चिन्तयामः इति एव। अद्य एवम् एतद्विषये अहं विस्तारं किमपि वक्तुं न इच्छामि। ममेव आन्तरिकं किमपि तत्र विचाराः भवन्ति। कृपया सर्वे गम्भीर्येण एतत् श्रुत्वा आलोचयन्तु इति वक्तुम् इच्छामि। ॐ जयतु जयतु संस्कृतं, जयतु जयतु भारतम्।